സർവമംഗളമംഗല്യേ ശിവേ സർവാർത്ഥസാധികേ ശരണ്യേ ത്രംബകേ ഗൗരി നാരായണി നമോസ്തുതേ. മധ്യമചരിതം ദ്വിതീയോധ്യായ. महिषासुरसैन्यवध. ऋषिरुवाच देवासुरमभ्युद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे. तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः. ततः पराजिता देवाः पद्मयोनीं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेश गरुडध्वजौ. यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्. सुरेन्द्रियाज्ञनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति. स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना. एतद्वः कथितं सर्वम् अमरारिविचेष्टितं शरणं च प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम्. इत्थं निशम्य देवानां वजांसि मधुसूदनः चकारकोपं शम्भुंश्च भृगुडीकुटिलाननौ. ततोऽधिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च. अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेज तच्चैक्यं समगच्छद. अतीव तेजसः कूडं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्धरम्. अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभून्नारी व्याप्तलोकत्रयं दिशा. यदभूञ्जाम्भवं तेजस्तेन जायत तन्मुखं यामेन चाभवन् केशा बाहवो विष्णुतेजसा. सौम्येन स्तनयोर्युग्मं मध्यमैन्द्रेण चाभवद वारुणेन जजं घोरु निदम्बस्तेजसा भुवाम्. ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिका. तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा. भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा. ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रावुरमरा महिषाद्धिदाः. शूलं शूलाद्विनिष्कृक्ष्य ददौ तस्येऽपि नागधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः. शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः. मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि. वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्. कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ. प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं. समस्तरोमकूपेषु निजरश्मीन् दिवाकरः. कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं. क्षीरोदश्चामलं हारमजरे च तथाम्बरे. चूडामणिं तथा दिव्यं कुण्डले कटकानि च. अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषु. नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम्. अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च. विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम्. अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम्. अम्लानपङ्कजां मालां शिरस्युरसि चापराम्. अददज्जलधिस्तस्यै पङ्कजं चादिशोभनम्. हिमवान् वाहनं सिंहं रत्नानि विविधानि च. ददावशून्यं सुरया पानपात्रं धनाधिप. शेषश्च सर्वनागेशो महामणिविभूषितं. नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम्. अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा.
सम्मानिता ननादोच्चैः सटहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभ अमायतादिमहता प्रतिशब्दो महानभूत चुक्षुभुः सकला लोकाः समुद्राश्च जगम्बिरे चचालवसुधाश्चेलुः सकलाश्च महीधराः जयेदि देवाश्च मुदा तामूचुः सिंहवाहिनी तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्टा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आह किमेतदिति क्रोधादाभाक्ष्यमहिषासुरः अभ्यदावदतं शब्दम् अशेषैरसुरैर्वृतः स ददर्श तदो देवीं व्याप्तलोकत्रयां त्युषा पादाक्रान्त्या नदभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपादाळां धनुर्जान्निस्वनेन तां दिशो भुजसहस्रेण समन्ताद् व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्धरं महिषासुरसेनानी चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरं कबलान्वितः रथानामयुधैः षड्भिरुदग्राख्यो महासुरः अयुध्यदायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नीतैरसिलो महासुरः अयुतानां शते षड्भिर्बाष्कलो युयुधे रणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत विडालाख्यो युधानां च पञ्चाशद्भिरथायुधैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहैर्वृताः युधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्दिनां दधा हयानां च वृदो युद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुभिश्शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सा विदेवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैवा प्रजिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽभिक्रुद्धो दुदःसडो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुदाशनः निःश्वासान् मुमुजेयांश्च युध्यमानारणेऽम्बिका ते एव सद्य सम्भूता गणाशतसहस्रशः युधुस्ते परशुभिर्बन्दी पालासि पट्टिशैः ते एव सद्य सम्भूता गणाशतसहस्रशः युधुस्ते परशुभिर्भिन्दी पालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तः पडहान् गणाशङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पादयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् अकर्षयत् केचिद्विधा कृतास्तिष्णैः खड्गपादैस्तथा परे विबोधिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निराकृताश्चरौघेण कृताः केचिद्रणाचिरे सेनानुकारिणः प्राणान् मुमुजुस्त्रिदशार्दनाः केषाञ्चित् बाहवश्चिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये वितारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः
कबन्धायुधुर्देव्या गृहीतपरमायुधाः न ददुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पादितैरधनागैश्वर्यसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्समहारणः शोणिदौघा महानद्यः सद्यस्तत्र विशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां दधाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाजयम् क्षणेन तन्महासैन्यमसुराणां दधाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाजयं सजसिंहो महानादमुसृजन् धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः अधैनां तुष्टुवुर्देवाः पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। तृतीयोऽध्यायः महिषासुरवध। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स देवीं शरवर्षेण पवर्षः समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा तदो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्दारं चैव वाजिनां चिच्छेदच्च धनुः सद्यो ध्वजं चादिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्चिन्नधन्वा विरथो हदाश्यो हदसारथिः अभ्यधावदतां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यधिवेगवान् तस्याः खड्गो भुजं प्राप्य पभालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्या महासुर जाज्वल्यमानं तेजोभिरविबिम्बमिमाम्बरात् दृष्ट्वा तदा पदश्चूलं देवी शूलममुञ्चत हदे तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगामगजारूढश्चामरस्त्रिदशार्धनः सोऽभिशक्तिं मुमोजाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहदां भूमौ पादयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्चिनत ततः सिंहसमुत्पत्य गजकुम्भान्धरस्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युद्धमानो ततस्तौ तस्मान्नागान्महीं गतौ युद्धादेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्च रणे देव्या शिलावृक्षादिभिर्हदः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धा गदापादैश्चूर्णयामास चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडाल्यस्यासिना कायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्ये यमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित् तुण्डप्रहारेण कुरक्षेपैस्तथापरान् लाङ्गुलत्ताडिदांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पादयामास भूतले निपात्य प्रमथानीकमभ्यधावदसोऽसुरः
സിംഹം ഹന്തും മഹാദേവ്യാः കോപം ചക്രേ തദോംബികാ. सोभिः कोपान् महावीर्यः कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गुलेन हदश्चाब्धिः प्लावयामास सर्वतः दुदशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शदशो निपेदुर्नभसोऽचलाः. इति क्रोधसमाधमादमापदन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत्. सा क्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृधे. ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिर छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत. तद एवाशु पुरुषं देवी चिच्चेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागज. करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्दत. तदो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम्. ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं बभौः पुनः पुनश्चैव जहासारुणलोचना. ननर्द चासुरस्सोऽपि बलवीरमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान्. सा च तान् प्रहृदांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम्. देव्युवाच गर्ज गर्जक्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः. ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरं पादेन्याक्रम्य कण्ठे च शूलैनैनमदाडयत्. ततः सोऽपि पदाक्रान्तस्तया निजमुखात् तथा अर्धनिष्क्रान्त एवादिदेव्या वीर्येण संवृतः. अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः. ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः. तुष्टुपुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपदयो नन्दुश्चाप्सरोगणाः. इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः. श्रीमहादेव्यै नमः.